ॐ श्री परमात्मने नमः। अथ दशमोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। भूय एव महाबाहो। भूय एव महाबाहो। शृणु मे परमं वचः। शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय। यत्तेऽहं प्रीयमाणाय। वक्ष्यामि हितकाम्यया। वक्ष्यामि हितकाम्यया। न मे विदुः सुरगणाः। न मे विदुः सुरगणाः। प्रभवं न महर्षयः। प्रभवं न महर्षयः। अहमादिर्हि देवानां। अहमादिर्हि देवानां। महर्षीणां च सर्वशः। महर्षीणां च सर्वशः। यो मामजमनादिं च। यो मामजमनादिं च। वेत्ति लोकमहेश्वरम्। वेत्ति लोकमहेश्वरम्। असम्मूढः समर्थेषु। असम्मूढः समर्थेषु। सर्वपापैः प्रमुच्यते। सर्वैः पापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोहः। बुद्धिर्ज्ञानमसम्मोहः। क्षमा सत्यं दमः शमः। क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावो। सुखं दुःखं भवो भावो। भयं च भयमेव च। भयं च भयमेव च। अहिंसा समता तुष्टिः। अहिंसा समता तुष्टिः। तपोदानं यशो यशः। तपोदानं भवन्ति भावा भूतानां मत्त एव पृथग्विदः। महर्षयः सप्त पूर्वे। महर्षयः सप्त पूर्वे। चत्वारो मनवस्तथा। चत्वारो मनवस्तथा। मद्भावा मानसा जाता। भावा मानसा जाता। येषां लोक इमां प्रजाः। येषां लोक इमां प्रजाः। एतां विभूतिं योगं च। मम यो वेत्ति तत्त्वतः। सोऽविकम्पेन योगेन युज्यते नात्र संशयः। युज्यते नात्र संशयः। अहं सर्वस्य प्रभवो। अहं सर्वस्य प्रभवो। मत्तः सर्वं प्रवर्तते। मत्तः सर्वं प्रवर्तते। इति मत्वा भजन्ते मां। इति मत्वा भजन्ते मां। बुधा भावसमन्विताः। बुधा भावसमन्विताः। मच्चित्ता मद्गतप्राणा। मच्चित्ता मद्गतप्राणा। बोधयन्तः परस्परं। बोधयन्तः परस्परं। कथयन्तश्च मां नित्यं। कथयन्तश्च मां नित्यं। तुष्यन्ति च रमन्ति च। तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां। तेषां सततयुक्तानां। भजतां प्रीतिपूर्वकं। भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं। ददामि बुद्धियोगं तत्। येन मामुपयान्ति ते। येन मामुपयान्ति ते। तेषामेवानुकम्पार्थ। तेषामेवानुकम्पार्थ। मम ज्ञानजं तमः। मम ज्ञानजं तमः। नाशयाम्यात्मभावस्थो। नाशयात्मभावस्थो। ज्ञानदीपेन भास्वता। ज्ञानदीपेन भास्वता। अर्जुन उवाच। अर्जुन उवाच। परं ब्रह्म परं धाम। परं ब्रह्म परं धाम। पवित्रं परमं भवान्। पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्य। पुरुषं शाश्वतं दिव्य। आदिदेवमजं विभो। आदिदेवमजं विभो। आहुस्त्वां ऋषयः सर्वे। आहुस्त्वां ऋषयः सर्वे। देवर्षिर्नारदस्तथा। देवर्षिर्नारदस्तथा। असितो देवलो व्यासः। असितो देवलो व्यासः। स्वयं चैव ब्रवीषि मे। स्वयं चैव ब्रवीषि मे। सर्वमेतद्रुतं मन्ये। सर्वमेतत्रं मन्ये। यन्मां वदसि केशव। यन्मां वदसि केशव। नहि ते भगवन् व्यक्तिं। नहि ते भगवन् व्यक्तिं। विदुर्देवान दानवाः। विदुर्देवान दानवाः। स्वयमेवात्मनात्मानं। स्वयमेवात्मनात्मानं। वेत्तत्वं पुरुषोत्तमं। वेत्तत्वं पुरुषोत्तमं। भूतभावन भूतेश। भूतभावन भूतेषु। देवदेव जगत्पते। देवदेव जगत्पते। वक्तुमर्हस्य शेषेण। वक्तुमर्हस्य शेषेण। दिव्यायात्मविभूतया। दिव्यायात्मविभूतया। याभिर्विभूतिभिर्लोका याभिर्विभूतिभिर्लोका मास्त्वं व्याप्य तिष्ठसि। कथं विद्यामहं योगी कथं विद्यामहं योगी त्वां सदा परिचिन्तये त्वां सदा परिचिन्तये। केषु केषु च भावेषु केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया चिन्त्योऽसि भगवन्मया। विस्तरेणात्मनो योगं विस्तरेणात्मनो योगं विभूतिं च जनार्दन विभूतिं च जनार्दन। भूयः कथय तृप्तिर्हि भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् शृण्वन्तो नास्ति मे मृतम्। श्री भगवानुवाच श्री भगवानुवाच। हन्त ते कथयिष्यामि हन्त ते कथयिष्यामि दिव्यायात्मविभूतयः दिव्यायात्मविभूतयः। प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे नास्त्यन्तो विस्तरस्य मे। अहमात्मा गुडाकेश अहमात्मा गुडाकेश सर्वभूताशयस्थितः सर्वभूताशयस्थितः। अहमादिश्च मध्यं च अहमादिश्च मध्यं च भूतानामन्त एव च भूतानामन्त एव च। आदित्यानामहं विष्णुर् आदित्यानामहं विष्णुर् ज्योतिषां रविरंशुमान् ज्योतिषां रविरंशुमान्। मरीचिर्मरुतामस्मि मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि नक्षत्राणामहं शशि। वेदानां सामवेदोऽस्मि वेदानां सामवेदोऽस्मि। देवानामस्मि वासवः देवानामस्मि वासवः। इन्द्रियाणां मनश्चास्मि इन्द्रियाणां मनश्चास्मि। भूतानामस्मि चेतना भूतानामस्मि चेतना। रुद्राणां शङ्करश्चास्मि रुद्राणां शङ्करश्चास्मि। तेषो यक्षरक्षसा तेषो यक्षरक्षसा। वसूनां पावकश्चास्मि वसूनां पावकश्चास्मि। मेरुशिखरिणामहं मेरुशिखरिणामहं। पुरोधसां च मुख्यं मां पुरोधसां च मुख्यं मां। विद्धि पार्थ बृहस्पतिं विद्धि पार्थ बृहस्पतिं। सेनानीनामहं स्कन्दः सेनानीनामहं स्कन्दः। सरसामस्मि सागरः सरसामस्मि सागरः। महर्षीणां भृगुरहं महर्षीणां भृगुरहं। गिरामस्मेकमक्षरं गिरामस्मेकमक्षरं। यज्ञानां जपयज्ञोऽस्मि यज्ञानां जपयज्ञोऽस्मि। स्थावराणां हिमालय स्थावराणां हिमालय। अश्वत्थः सर्ववृक्षाणां अश्वत्थः सर्ववृक्षाणां। देवर्षीणां च नारद देवर्षीणां च नारद। गन्धर्वाणां चित्ररथः गन्धर्वाणां चित्ररथः। सिद्धानां कपिलो मुनिः सिद्धानां कपिलो मुनिः। उच्चैश्रवसमश्वानां उच्चैश्रवसमश्वानां। विद्धि माममृतोद्भवम् विद्धि माममृतोद्भवम्। ऐरावतं गजेन्द्राणां ऐरावतं गजेन्द्राणां। नराणां च नराधिपम्। आयुधानामहं वज्रम् आयुधानामहं वज्रम्। धेनूनामस्मि कामधुक् धेनूनामस्मि कामधुक्। प्रजनश्चास्मि कन्दर्पः प्रजनश्चास्मि कन्दर्पः। सर्पाणामस्मि वासुकी सर्पाणामस्मि वासुकी। अनन्तश्चास्मि नागानां अनन्तश्चास्मि नागानां। वरुणो यादसामहं वरुणो यादसामहं। पितॄणामर्यमा चास्मि पितॄणामर्यमा चास्मि। यमः संयमतामहं यमः संयमतामहं। प्रह्लादश्चास्मि दैत्यानां प्रह्लादश्चास्मि दैत्यानां। कालकलयतामहं कालकलयतामहं। मृगाणां च मृगेन्द्रोऽहं मृगाणां च मृगेन्द्रोऽहं। वैनतेयश्च पक्षिणां वैनतेयश्च पक्षिणां। पवनः पवतामस्मि पवनः पवतामस्मि। रामशस्त्रभृतामहं रामशस्त्रभृतामहं। दशानां मकरश्चास्मि दशानां मकरश्चास्मि। स्रोतसामस्मि जाह्नवी स्रोतसामस्मि जाह्नवी। सर्गाणामादिरन्तश्च सर्गाणामादिरन्तश्च। मध्यं चैवाहमर्जुन मध्यं चैवाहमर्जुन। अध्यात्मविद्या विद्यानां अध्यात्मविद्या विद्यानां। वादप्रवदतामहं वादप्रवदतामहं। अक्षराणामकारोऽस्मि अक्षराणामकारोऽस्मि द्वन्द्वः च। अहमेवाक्षयः कालो दाताहं विश्वतो मुखम्। मृत्युः सर्वहरश्चाहं मद्भवश्च भविष्यताम्। कीर्तिः श्रीर्वाक्च नारीणाम् स्मृतिर्मेधा धृतिः क्षमा। बृहत्साम तथा साम्ना गायत्री छन्दसाम। मासानां मार्गशीर्षोः ऋतूनां कुसुमाकर। अस्मि तेजस्तेजस्विनाम। जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम्। वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय। मुनीनामप्यहं व्यासः कवीनामुशना कविः। दण्डोदमयतामस्मि नीतिरस्मि जिगीषता। मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम्। यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्स्यात् मया भूतं चराचरम्। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप। एष तु देशतः प्रोक्तो विभूतेर्विस्तरो मया। यद्यद्विभूतिमत्सत्त्वं श्रीमदुर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश सम्भवम्। अथवा बहुनैतेन किं ज्ञातेन तवार्जुन। इष्टभ्याहमिदं कृष्ण मेकांशेन स्थितो जगत्। मेकांशेन स्थितो जगत्। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः।